शुक्ं वरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्ते कल्मषम् पराशरात्मजं वन्दे शुकदाकं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै निधये वासिष्ठाय नमो नमः अधिकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे चेत् स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पाय न उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरश्शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिरम् वाच किमेकं दैवतम् लोके किम् वाप्येकम् परायणम् सुवन्तः कङ्कमर्चन्त प्राप्नुयुर्मान वा शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किञ्जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मोवाच जगत्प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यम् भक्त्या पुरुषमव्ययम् ध्यायम् सुवन्नमस्यम् शयजमाणस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् श्लोकाध्यक्षम् स्तुवन् नित्यम् सर्वदुःखातिगो भवेन् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् श्लोकनाथम् महद्भूतम् सर्वभूत भवद्भवम् केष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् तवैरत्यैन्न सदा परमम् व्यो महत्तेजः परमम् यो महत्तपः परमम् यो महद्ब्रह्म परमम् यः पलायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूतानाम् यो मेयत्रिया यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयन् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम् यानि नामानि गौनानि विख्यातानि महात्मनः ऋषिभि परिगीतानि तानि वक्ष्यामि भूते ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनु तथा देवो भगवान् देवकी सुपः अमुतांशुद्भवो नीजम् शक्तिर्देव किन्दिनः कृतामाहृदयम् तस्य शान्त्यत्वे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभुविष्णुम् महेश्वरम् अनेकरूप दैत्यान्तम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुच्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकीनन्दनश्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः धर इत्यत्र रक्षोभ्य इति नेत्रम् त्रिसामासामजसामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनकार इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णु कीर्त्यर्थे सहस्रनाम जनियोगः ध्यानम् श्रीयोजङ्गदेशे शुचिमणि विरतस्यैकते मौक्तिकानाम् माला सुप्तासनस्य शुभ्रैरभ्रैरभ्रैरुपरि विरचितैर्मुक्तभीयूषवर्षैः आनन्दीनः पुण्यादरिणैन गदा शङ्ख पाणि गुःपादौ यस्य नाभिर्वीरसुरनिलश्चन्द्र सूर्यौ च नेत्रे कन्नावाचा दहनो यस्य वास्तेऽयमग्भिः अन्तस्थम् यस्य विश्वम् सुरनरखग गो भोगि गन्धर्वजैत्यैः चित्तम् रं रम्यते तं त्रिभुवन विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्तारम् भुजन शयनम् पद्मनाभम् सुरेशम् विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनं योगिभिध्यानगम्यम् वन्दे सर्वलोकैकनाथम् मेघश्यामम् पीतकौशेयवासम् श्रीवत्साङ्गं कुभोद्भासिताङ्गम् पुण्योपेदम् पुण्डलीकाय द्राक्षम् विष्णुं वन्दे सर्वलोकैकनाथम् समस्तमस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे सशङ्खचक्रं सकिरीट कुण्डलम् सपीतवस्त्रं सरसि हारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेम सिंहास नोतनी आसीनवम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षम् रुक्मिणी सत्यभामाभ्यां च विश्वं विष्णुम् नजत्कारो भूतभव्यभवत् प्रभुः भूतदृग्भूतमृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानाम् परमागतिः अव्ययपुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेत प्रधानपुरुषेश्वरः नारसिंहव श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्व शिवस्थानुर्भूतानिधिरव्ययः सम्भवो भव भक्ता प्रभव प्रभुरीश्वरः स्वयम्भूष्यम्बुराजित्यक्षोमः स्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषि केश विश्वकर्मा मनुस्पष्टा स्थविष्ठस्थविरोद्ध्रुवः अग्राशैशाश्वत कृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिकुब्धाम पवित्रम् मङ्गलम् परम् ईशानप्राणरप्राणो ज्येष्ठ श्रेष्ठप्रजापतिः हिरण्यगद्भो भूगद्भो माधवो मधुसूदनः ईश्वरो विक्रमी मेधावी विक्रमक्रमः अनुत्तमो दुराध्यकृतिरस्मवान् सुरेशः शरणम् शर्म विश्वरेकः प्रजा भवः अधः संवत्सरोग्यालप्रत्ययः सर्वदर्शनः अजत् सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः कृषा कपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमनास्तक्त्य समात्मा संविदस्तमः अमोघ पुण्डरीकाक्षो वृष कर्मा वृषाकृतिः रुद्रो बहु शिराभ्रुर्विश्वयो निःशुचिश्रवाः अमृत शाश्वतस्थाणुर्वरारोहो मह तपाः सर्वदः सर्वविद्वानुर्विश्वरवित्तमिः लोकाध्यक्षस्वराध्यक्षो धर्माध्यक्ष कृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदा द्विजः अनभो विजयो जेता विश्वयोनिःपुनर्वसुः उपेन्द्रो वामनः प्रांशु रमोघुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मानि यमो यमः स्वेद्यो वैद्यस्तदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर् महावीर्यो महाशक्तिर् महाद्युतिः अनिर्देश्य वपुश्रीवानहे आत्मा महादृभुति महे श्वासो महीभक्तः श्रीनिवासस्सङ्गतिः अनिरुद्धस्तुरानन्दो गोविन्दो गोविदम्पतिः मरिचिद्दमनोऽहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्सु तपः पद्मनाभप्रजापतिः अमृत्युः सर्व दृक्सिंहत्सन्धाता सन्धिमान् स्थिरः अजो दुङ्घ्यास्ता विश्रुदात्मा सुराः गुरुगुरुतमो धावत् सत्य सत्य पराक्रमः निमिटो निमिट सग् अग्रणी द्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षत् सहस्रपाद आवर्तनो निवृत्तात्मा संवृतस्सम्प्रमर्दनः अगस्संवक्त गोगन्धिरहिरो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वभुक् विभुः तत्कर्ता स्यन्धुर्नारायणो नरः असङ्ख्येयोप्रमेयात्मा विशिष्ट शिष्टकृतृजिः सिद्धार्थः सिद्धसङ्कल्पसिद्धिसिद्धिधाधनः वृषा वृषभो विष्णुर् वृषपर्वा वृषोदरः स्वध्वनो वर्धमानश्च विविक्त विविक्तश्रुतिसादरः सुभुजो दुर्धरो वाग्नी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपशिपिमिष्टप्रकाशनः ओजस्तेजोद्युतिजरप्रकाशात्मा प्रतापणः सिद्धस्पष्टाक्षरो मन्त्रश्चन्द्राम् शुभास्कर द्युतिः अमृतांशुद्भवो भानुश्यधबिन्धुः सुरेश्वरः औषधम् जग तत्सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्तान्तः कामः कामप्रदप्रभुः युगादिकृद्युगामत्तो नैकमायो महाशनः अदृश्योव्यक्तरूपश्च सहस्रजितनन्तजिते शिष्टो विशिष्टश्चिष्टे तः शिखण्डीजघुषो भृषः क्रोधः क्रोध कृतविश्वबाहुर्महीधरः अच्युतप्रतिथ प्राणप्राणदोगासवानुजः अपां निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः कन्दस्कन्दधरोधुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुराजिदेवः पुरन्दरः अशोकस्तारणस्तार शूरशौरिर्जनेश्वरः अनुकूलश्च तावत्त पद्मीपद्मनिभेक्षणः पद्मनाभोरनिन्दाक्षपद्मगर्भशरीरभृत् महद्भिहृद्धो वृद्धात्सा महाक्षोगरुडध्वजः अरुलश्शरभो भीवत् समयज्ञो हरिहरिः सर्वलक्षणलक्षण्यो लक्ष्मी समितिञ्जयः तिक्षरो रोहितो मार्गो हेतुर्गामोदरस्थः महीधरो महाभागो वेगवानविदाशनः उद्भवः क्षोभणो देवः श्रीगद्भक्तरणेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानरोद्धुवः परधिपरमस्पष्टतुष्टपुष्टशुभेक्षणः मो विरामो विरतो मार्दो नेयोनयोनयः ने वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुषप्राणप्राणदप्रणवक्रतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षयः ऋतुस्तु दक्षिणकार परमेश्वीपरिग्रहः उग्रसंवत्तरो दक्षो विश्रामो विश्वदक्षिणः रिस्तारस्थावरस्थानुप्रमाणम् बीजमव्ययम् अथो नो महाकोशो महाभोगो महाधनः अनिर्विन्यस्थविष्ठो भूर्धर्म यूपो महामखः नक्षत्रने निर्नक्षत्रे क्षमः क्षामस्तमीहनः यज्ञैद्यो मेद्यश्च क्रतुस्सत्त्वम् तदङ्गलिः सर्वदर्शी विमुक्तात्मा सर्वज्ञोद्यानमुत्तमम् सुव्रतस्सुमुखत् सूक्ष्म सुघोषत्सु खलुस्व हृदि मनोहरोधिक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापीनैतात्मानैकर्म हृदि वक्तलो वक्तलो वक्त्री रक्तभोधनेश्वरः धर्म कुब्धर्मी दल सक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता श्रुतलक्षणः लभस्ति हे निश्च सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः पुत्ररो गोप दुर्गोप्ताज्ञानः सोमपोमृतसोक् पुरुदत्तमः विनयो जयः सत्यसन्धो दाशार्घस्तात्त्व दम्पतिः जीवो विनयिता साक्षी भुन्दोमितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्घस्वाभाव्यो धीरामित्रप्रमो आनन्दोनन्दनो नन्द नंदा सत्यधर्मात्रिविक्रमः महर्षिकमिलाचार्य कृतज्ञो मेदिनीपतिः त्रिवरत्रिदशाध्यक्षो महाशृङ्गकृतान्तकृते महावराहो गोविन्द सुषेणः कनकङ्गनी दुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः मेधा स्वाङ्गो जिरकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनोः भगवान् बलहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यसहिष्णुर्गतिसप्तमः धन्वाखण्ड परशुद्धारुणो द्रविण प्रदः दिवस्पृक् सर्वदृत्यासो वाचस्पतिरयो निजः कृतामाधामद्राम निर्वाणम् भेषयम् बृहत् सन्न्यासवृक्षमशान्तो निष्ठा यान्तिः परायणम् शुभाङ्गशान्ति दक्षिष्टा कुमुद कुवलेशयः गोहितो गोपदे गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप प्राक्षेम शिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीर श्रीर श्रीनिवास श्रीनिधि श्रीनिभावनः श्रीधर श्रीकर श्रेयः श्रीमालोकत्रयाश्रयः स्वक्षस्वङ्गश्चकानन्दो नन्दि ज्योतिर्गणेश्वरः विदिदात्मा विधेयात्मा तक्तिच्छिन्न संशयः पुरीर्णः सर्वतश्च क्षुरनीशश्च स्थिरः भूषयो भूषणो भूतिर्विशोकच्छोकनाशनः अच्युष्मानच्चित् कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रत्युम् नोपित विक्रमः कालनेमिनिभा वीर शौरीशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवक्केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म नृद्ब्रह्म ब्रह्म ब्रह्म निवर्ध्वनः ब्रह्म निर्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाकमो महाकर्मा महातेजामहोरगः महाकतुम् महायज्ञ महायज्ञो महाहविः संयत् प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरणामयः मनोजवस्तीथगरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसु वसुमनाहविः सज्जति सत्कृतिस्सत्ता सद्भूतिस्तत्परायणः शूरतेनो यदुश्रेष्ठस्सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वासुनिलयो नलः दक्तः दत्तदो धृत्वा दुद्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्ति श्यत्या शदाननः एव नैकस्थवम् यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चङ्गनाङ्गली ीरः वृषभः शून्यो घृता क्षीरजलश्चरः अमानि भारदो मान्यो लोक स्वामी सुमेधा मेधयो धन्य सत्यमेधाधराधरः तेनो वृषोद्युतिधरत् वरः प्रग्रहो निग्रहो व्यग्रो नैक शृङ्गोगराग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विवेकपात् समावक्तो निवृत्तात्मा दुर्जयो दुरविक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकतारङ्गतन्तुष्टम् सुवर्ध्वनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रक्तनाभः सुलोचनः अस्तो वाजसनः शृङ्गी जयन्तः सर्वविद्यः सुवर्णबिन्दु रक्षोभ्यः सर्व वागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदुन्द्रुन्द्र पद्यन्यपावनो निलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभस् सु मृगसिद्ध्यशत्रुजिच्छत्रुतापनः यद्रोधो दुङ्गरोष्ट्रक्षाणूरान्ध्रैषूदनः सहस्राश्चित् सप्तजि खुस्सप्तैः सप्तवाहनः अमूर्तिरन् भोतिन्त्यो भयगृद्भयनाशनः अनुबृहत्त शस्थूलो गुणनिर्गुणो महान् अजदत्स्वस्य प्राग्वं शोभंश वर्धनः योगी योगीश सर्वकामदः आश्रमश्रवणः क्षामः सुपर्नो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजित सर्वसहो नियन्त्राणि यमो यमः सत्त्ववान् सात्विकस्तधर्मपरायणः अभिप्रायप्रियाहोहप्रियकृत्यवर्धनः विहाय सगदिज्योतिः सुरुचित्कुतः विभुः कविर्विलोचनः सूर्यकविदारोचनः अनन्तोऽभूत बुद्धोक्ता सुखदो नैगजोऽग्रजः अनिर्विन्नः लोकाधिष्ठानमद्भुतः सनात्सनातनतमः कपिलः कपिरं व्ययः स्वस्ति गः स्वस्ति कृत्स्वस्ति स्वस्ति भुक्त्वस्ति दक्षिणः अरोगः कुण्डली चक्री विक्रम यूर्जितशासनः शब्दातिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरप्रेषो दक्षो दक्षिणः क्षमिणाम् रिदृत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो रणो दुष्कृतिः पुण्यो दुःस्वप्रनाशनः वीरः रक्षः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्युर्भयापहः चतुरश्रो गभीरात्मा गिरिजोऽग्यादिजोधिजः अनाधिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरङ्गदः जननो जन जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वरस्तथाचार प्राणरप्रणवप्रणः प्रमाणम् प्राणनिलय प्राणभृप्राणजीवनः तत्त्वम् तत्त्वविदेकात्मा विवेकात्मा जन्म यज्ञो यज्ञपदि यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञवृद्यज्ञकृत्यज्ञी यज्ञभुज्ञसाधनः यज्ञान्तकृ यज्ञ दुह्यवर्णन्नाद एव च आत्मयो निःस्वयम् जातो वैखानसामगायनः देवकी नन्दन स्रष्टाक्षितीश पापनाशनः शङ्ख बृन्दकी चक्रीशाङ्गधन्वा तथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधों नमयति परमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु वरमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु बनवाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इतीदम् कीर्तये यस्य केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानामशेषेण प्रकीर्तितम् यैदम् श्रृणुयान् नित्यम् यश्चापि परिकीर्तये न शुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्त ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्वा भरतवृद्धस्य क्षुद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चाख्यमाप्नुयात् कामानवाप्नुयात् कामी प्रजासी चाप्रिया प्रिया भक्तिमान्यः सदोत्थाय शुचिश्च जगमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रीर्तये यश प्राप्नोति विपुलम् याति प्राधान्यमेव च अजदाम् श्रियमाप्नोति श्रेयप्राप्नोत्यनुत्तमम् न भयम् क्वराप्नोति वीर्यम् तेजश्च विन्दति भवस्य रोगोद्युतिमान् भररूपगुणान्वितः रोगात्तोमुच्यते रोगाद्बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपणः दुर्गान्यति तरस्याशु पुरुषः पुरुषोत्तमम् सुवन्नाम सहस्रेण नित्यम् भक्तिसमन्वितः वासुदेवाश्रयो मत्यो वासुदेवपरायणः सर्वपापविशुद्धात्पायातिर्ब्रह्मसनातनम् न वासुदेवभक्तानामशुभम् विद्यते क्वचित् जन्म मृत्युजराव्याधिभयम् नैवोपजायते इमं तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसु कक्षान्ति श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यम् न लोभो न शुभामतिः भवन्ति कृतपुण्यानाम् भक्तानाम् पुरुषोत्तमी द्यौतचन्द्रास्तनक्षत्राखं दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विदधानि महात्मनः चतुरासुरगन्धर्वम् सयक्षोरगराक्षसम् जगत्पशे वत्ततेजम् कृष्णस्य स चराचरम् इन्द्रियाणि मनोबुद्धिस्तत्त्वम् तेजोबलम् धृतिः वासुदेवात्मकान्याहुः क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमम् परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयप्रितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमम् चेदम् जयन्नारायणोद्भवम् योगो ज्ञानम् तथा साङ्ख्यम् विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वम् जनाद् एको विष्णुम् महद्भूतम् स्त्रीलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुवम् व्ययः इमंस्तवम् भगवतो विष्णो व्यासेन कीर्तितम् प्रदेत्य इच्छेत् पुरुष श्रेयत् प्राप्तुम् सुखानि च विश्वेश्वरमयम् देवम् जगत् प्रभुवव्ययम् भजन्ति ये पुष्कराक्षं ले यान्ति पराभवम् लते यान्ति पराभवम् उन्नमयति अर्जुनोवाच पद्मपत्रनिशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानाम् त्राता भवजनार्दन श्रीभगवानुवाच व्योमाम् नाम सहस्रेण स्तोतुमिच्छति पाण्डवा सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयोन्नम इति व्यासौ वाच वासुदेवस्य वासितं भुवनत्रयम् सर्वभूतनिवासोऽ वासुदेव नमोस्तु ते वासुदेव नमोस्तुतो पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वरो वाच श्रीराम राम रामेति रमे श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने राम नाम वरान नमो इति ब्रह्मोवाच नमोत्रन्ताय सहस्रमूर्तये सहस्रपादाक्षि पादाक्षिशिरो सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमो नम इति सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः श्री भगवानुवाच अनन्याश्चिन्तयन्तो मा ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमम् अहाम्यहम् परित्राणाय राघूनाम् विनाशाय च दुष्कृताम् धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ता विषण्णा भीता घोरेषु च व्याधिषु संकीर्त्य नारायण शब्दमात्रं विमुक्त दुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायति समर्पयामि